श्री पार्वती वल्लभ नीलकंठाष्टक। नमो भूतनाथं नमो देवदेवं नमः कालकालं नमो दिव्यतेजः नमः कालभस्मं नमः शान्तशीलं भजे पार्वती वल्लभं नीलकण्ठं सदा तीर्थसिद्धं सदा भक्तरक्षं सदा शैव पूज्यं सदा शुभ्रभस्मं सदा ध्यानयुक्तं सदा ज्ञानतल्पं भजे पार्वती वल्लभं नीलकण्ठं श्मशाने शयानं महास्थानवासं शरीरं गजानं सदा चरमवेष्टं पिशाचादिनाथं पशूनां प्रतिष्ठं भजे पार्वती वल्लभं नीलकण्ठं फणिनागकण्ठे भुजङ्गाद्यनेकं गले रुण्डमालं महावीरशूरं कटिव्याघ्रचर्मं चिताभस्मलेपं भजे पार्वती वल्लभं नीलकण्ठं शिरशुद्धगङ्गा शिवा वामभागं बृहद्दीर्घकेशं सदा मां त्रिनेत्रं फणिनागकर्णं सदा बालचन्द्रं भजे पार्वती वल्लभं नीलकण्ठं करे शूलधारं महाकष्टनाशं सुरेशं परेशं महेशं जनेशं धनेशस्तुवेशं ध्वजेशं गिरीशं भजे पार्वती वल्लभं नीलकण्ठं उदानं सुदासं सुकैलासवासं धरानिर्धरं संस्थितं ह्यादिदेवम् अजं हेमकल्पद्रुमं कल्पसेव्यं भजे पार्वती वल्लभं नीलकण्ठं मुनीनां वरेण्यं गुणं रूपवर्णं द्विजानां पठन्तं शिवं वेदशास्त्रम् अहो दीनवत्सं कृपालुं शिवं तं भजे पार्वती वल्लभं नीलकण्ठं सदा भावनातं सदा सेव्यमानं सदा भक्तिदेवं सदा पूज्यमानं मया तीर्थवासं सदा सेव्यमेकं भजे पार्वती वल्लभं नीलकण्ठं श्रीप्रदोषस्तोत्रम् ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्य भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरत्मिताभिरमुङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यते विभूतिपवित्रगात्रा देवास्तावदुमासहायचरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तदपूजा विरतः कदापि न भवन्त्येवामृतास्वादने को वा शाद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान्
जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठाति वरिष्ठयमपुकुलस्त्रियो निगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलये प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः ब्रह्माण्डानि पुनादि शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः ततसन्तानसमृद्धिरप्युनदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा देव्युच्चयः सन्ततम् तदपादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः शान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यविनयः अत्यादरादादर व्याहारैर्हरशङ्करस्मरहर त्रहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद गन्धैर्मरन्दान्विते कुन्दैररचयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सदसङ्गे दिनयापनं भवतु मे यः सायमीशार्चनम् ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पूरादरास्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः वासः शानमयमस्तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनु भूतिप्रभाभूषितः रुद्राक्ष्याभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्षमां रक्ष्यं प्रेक्ष्य परेक्ष्य मामकधिया रक्षेति यः संवसेत् पाताले पुरगेश्वर प्रभृतयः श्रीहाटकेशार्चनम् सायं सन्ततमेव शान्तहृदयाः सायं वधो संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुदैर्नाट्यादिभिश्चान्वः सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनित्क्लेशं च सम्प्राप्यते संसारार्णवमज्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यमस्य वसकृता सदसङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिहवा धारः सुराराधितः तदपादाम्बुजपूजनेन भगवान् फालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किमतः सायमुमा सहायचरणाम्भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं भुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तद्वन्नान्यविशेषकारनियमा
चारः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। नमो भूतनाथं नमो देवदेवं नमः कालकालं नमो दिव्यतेजः नमः कालभस्मं नमः शान्तशीलं भजे पार्वती वल्लभं नीलकण्ठं सदा तीर्थसिद्धं सदा भक्तरक्षं सदा शैव पूज्यं सदा शुभ्रभस्मं सदा ध्यानयुक्तं सदा ज्ञानतल्पं भजे पार्वती वल्लभं नीलकण्ठं श्मशाने शयानं महास्थानवासं शरीरं गजानं सदा चरमवेष्टं पिशाचादिनाथं पशूनां प्रतिष्ठं भजे पार्वती वल्लभं नीलकण्ठं फणिनागकण्ठे भुजङ्गाद्यनेकं गले रुण्डमालं महावीरशूरं कटिव्याघ्रचरमं चिताभस्मलेपं भजे पार्वती वल्लभं नीलकण्ठं शिरशुद्धगङ्गा शिवा वामभागं बृहद्दीर्घकेशं सदा मां त्रिनेत्रं फणिनागकर्णं सदा बालचन्द्रं भजे पार्वती वल्लभं नीलकण्ठं करे शूलधारं महाकष्टनाशं सुरेशं परेशं महेशं जनेशं धनेशस्तुवेशं ध्वजेशं गिरीशं भजे पार्वती वल्लभं नीलकण्ठं उदानं सुदासं सुकैलासवासं धरानिर्धरं संस्थितं ह्यादिदेवम् अजं हेमकल्पद्रुमं कल्पसेव्यं भजे पार्वती वल्लभं नीलकण्ठं मुनीनां वरेण्यं गुणं रूपवर्णं द्विजानां पठन्तं शिवं वेदशास्त्रम् अहो दीनवत्सं कृपालुं शिवं तं भजे पार्वती वल्लभं नीलकण्ठं सदा भावनातं सदा सेव्यमानं सदा भक्तिदेवं सदा पूज्यमानं मया तीर्थवासं सदा सेव्यमेकं भजे पार्वती वल्लभं नीलकण्ठं। श्रीप्रदोषस्तोत्रम् ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरत्मिताभिरमुङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमासहायचरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तदपूजा विरतः कदापि न भवन्त्येवामृतास्वादने को वा शाद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः
सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवम् पापिष्ठाति वरिष्ठयमपुकुलस्त्रियो निगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलये प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः ब्रह्माण्डानि पुनादिशङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः ततसन्तानसमृद्धिरप्युनदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम् तदपादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यविनयः अत्यादरादादर व्याहारैर्हरशङ्करस्मरहर त्रहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः शेराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद गन्धैर्मरन्दान्विते कुन्दैररचयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सदसङ्गे दिनयापनं भवतु मे यः सायमीशार्चनम् ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पूरादरास्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः वासः शानमयमस्तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनु भूतिप्रभाभूषितः रुद्राक्ष्याभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्षमाम् रक्षं प्रेक्ष्य परेक्ष्य मामकधिया रक्षेति यः संवसेत् पाताले पुरगेश्वर प्रभृतयः श्रीहाटकेशार्चनम् सायं सन्ततमेव शान्तहृदयाः सायं वधो संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुदैर्नाट्यादिभिश्चान्वः सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनित्क्लेशं च सम्प्राप्यते संसारार्णवमज्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यमश्यवसकृता सदसङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिहवा धारः सुराराधितः तदपादाम्बुजपूजनेन भगवान् फालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किमतः सायमुमा सहायचरणाम्भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं भुर्भगो
न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तद्वन्नान्य विशेषकार नियमा चारः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। नमो भूतनाथं नमो देवदेवं नमः कालकालं नमो दिव्यतेजः नमः कालभस्मं नमः शान्तशीलं भजे पार्वती वल्लभं नीलकण्ठं सदा तीर्थसिद्धं सदा भक्तरक्षं सदा शैव पूज्यं सदा शुभ्रभस्मं सदा ध्यानयुक्तं सदा ज्ञानतल्पं भजे पार्वती वल्लभं नीलकण्ठं श्मशाने शयानं महास्थानवासं शरीरं गजानं सदा चरमवेष्टं पिशाचादिनाथं पशूनां प्रतिष्ठं भजे पार्वती वल्लभं नीलकण्ठं फणिनागकण्ठे भुजङ्गाद्यनेकं गले रुण्डमालं महावीरशूरं कटिव्याघ्रचरमं चिताभस्मलेपं भजे पार्वती वल्लभं नीलकण्ठं शिरशुद्धगङ्गा शिवा वामभागं बृहद्दीर्घकेशं सदा मां त्रिनेत्रं फणिनागकर्णं सदा भालचन्द्रं भजे पार्वती वल्लभं नीलकण्ठं करे शूलधारं महाकष्टनाशं सुरेशं परेशं महेशं जनेशं धनेशस्तुवेशं ध्वजेशं गिरीशं भजे पार्वती वल्लभं नीलकण्ठं उदानं सुदासं सुकैलासवासं धरानिर्धरं संस्थितं ह्यादिदेवम् अजं हेमकल्प द्रुमं कल्पसेव्यं भजे पार्वती वल्लभं नीलकण्ठं मुनीनां वरेण्यं गुणं रूपवर्णं द्विजानां पठन्तं शिवं वेदशास्त्रम् अहो दीनवत्सं कृपालुं शिवं तं भजे पार्वती वल्लभं नीलकण्ठं सदा भावनातं सदा सेव्यमानं सदा भक्तिदेवं सदा पूज्यमानं मया तीर्थवासं सदा सेव्यमेकं भजे पार्वती वल्लभं नीलकण्ठं। श्रीप्रदोषस्तोत्रम् ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरत्मिताभिरमुङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तदपूजा विरतः कदापि न भवन्त्येवामृतास्वादने
को वा शाद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवम् पापिष्ठाति वरिष्ठयमपुकुलस्त्रियो निगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलये प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः ब्रह्माण्डानि पुनादिशङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः ततसन्तानसमृद्धिरप्युनदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यव्युच्चयः सन्ततम् तदपादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यविनयः अत्यादरादादर व्याहारैर्हरशङ्करस्मरहर त्रहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद गन्धैर्मरन्दान्विते कुन्दैररचयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सदसङ्गे दिनयापनं भवतु मे यः सायमीशार्चनम् ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पूरादरास्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः वासः शान्मयमस्तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनु भूतिप्रभाभूषितः रुद्राक्ष्याभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्षमाम् रक्ष्यं प्रेक्ष्य परेक्ष्य मामकधिया रक्षेति यः संवसेत् पाताले पुरगेश्वर प्रभृतयः श्रीहाटकेशार्चनम् सायं सन्ततमेव शान्तहृदयाः सायं वधो संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुदैर्नाट्यादिभिश्चान्वः सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनित्क्लेशं च सम्प्राप्यते संसारार्णवमज्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यमश्यवसकृत सदसङ्गतेस्तत्फलम् सायस्यास्त्य स एव भाग्यनिहवा धारः सुराराधितः तदपादाम्बुजपूजनेन भगवान् फालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम्
किमतः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं भुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तद्वन्नान्य विशेषकार नियमा चारः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। नमो भूतनाथं नमो देवदेवं नमः कालकालं नमो दिव्यतेजः नमः कालभस्मं नमः शान्तशीलं भजे पार्वती वल्लभं नीलकण्ठं सदा तीर्थसिद्धं सदा भक्तरक्षं सदा शैव पूज्यं सदा शुभ्रभस्मं सदा ध्यानयुक्तं सदा ज्ञानतल्पं भजे पार्वती वल्लभं नीलकण्ठं श्मशाने शयानं महास्थानवासं शरीरं गजानं सदा चरमवेष्टं पिशाचादिनाथं पशूनां प्रतिष्ठं भजे पार्वती वल्लभं नीलकण्ठं फणिनागकण्ठे भुजङ्गाद्यनेकं गले रुण्डमालं महावीरशूरं कटिव्याघ्रचरमं चिताभस्मलेपं भजे पार्वती वल्लभं नीलकण्ठं शिरशुद्धगङ्गा शिवा वामभागं बृहद्दीर्घकेशं सदा मां त्रिनेत्रं फणिनागकर्णं सदा बालचन्द्रं भजे पार्वती वल्लभं नीलकण्ठं करे शूलधारं महाकष्टनाशं सुरेशं परेशं महेशं जनेशं धनेशस्तुवेशं ध्वजेशं गिरीशं भजे पार्वती वल्लभं नीलकण्ठं उदानं सुदासं सुकैलासवासं धरानिर्धरं संस्थितं ह्यादिदेवम् अजं हेमकल्प द्रुमं कल्पसेव्यं भजे पार्वती वल्लभं नीलकण्ठं मुनीनां वरेण्यं गुणं रूपवर्णं द्विजानां पठन्तं शिवं वेदशास्त्रम् अहो दीनवत्सं कृपालुं शिवं तं भजे पार्वती वल्लभं नीलकण्ठं सदा भावनातं सदा सेव्यमानं सदा भक्तिदेवं सदा पूज्यमानं मया तीर्थवासं सदा सेव्यमेकं भजे पार्वती वल्लभं नीलकण्ठं। श्रीप्रदोषस्तोत्रम् ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरत्मिताभिरमुङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर्
बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तदपूजा विरतः कदापि न भवन्त्येवामृतास्वादने को वा शाद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवम् पापिष्ठाति वरिष्ठयमपुकुलस्त्रियो निगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलये प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः ब्रह्माण्डानि पुनादिशङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः ततसन्तानसमृद्धिरप्युनदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम् तदपादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यविनयः अत्यादरादादर व्याहारैर्हरशङ्करस्मरहर त्रहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः शेराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद गन्धैर्मरन्दान्विते कुन्दैररचयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सदसङ्गे दिनयापनं भवतु मे यः सायमीशार्चनम् ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पूरादरास्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः वासः शानमयमस्तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनु भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्षमाम् रक्ष्यं प्रेक्ष्य परेक्ष्य मामकधिया रक्षेति यः संवसेत् पाताले पुरगेश्वर प्रभृतयः श्रीहाटकेशार्चनम् सायं सन्ततमेव शान्तहृदयाः सायं वधो संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुदैर्नाट्यादिभिश्चान्वः सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनित्क्लेशं च सम्प्राप्यते संसारार्णवमज्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यमश्यवसकृत सदसङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिहवा
धारः सुराराधितः तदपादाम्बुजपूजनेन भगवान् फालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किमतः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं भुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तदवन्नान्य विशेषकार नियमा चारः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि।